नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। भारतराष्ट्रस्य प्रथमगणनीयः रैफल शूटिंग भुजुण्डिगा सन्तानतारकः जस्पाल राणा महोदयः दिवङ्गतः। हृदयाघातेन एव 59 वयस्कस्य अस्य अन्त्यम्। उत्तराखण्डराज्ये उत्तरकाशीराज्ये लब्धजन्मा जस्पाल राणा महोदयः 1920 वर्षे इटली राष्ट्रे संबल्स्यमान विश्वविजेता शूटिंग स्पर्धायां कनिष्ठविभागे विश्वविक्रमं सुवर्णमुद्रया अस्थापयत्। 2006 वर्षे खत्तर एशिया मेलायां 3 सुवर्णमुद्राः 1 रजतमुद्राश्च सह सम्पाद्य भारतराष्ट्रस्य यशः औन्नत्ये स्थातुं यत्नं कृतवान् आसीत्। 1920 वर्षे भारतराष्ट्रम् अर्जुनपुरस्कारं, पुनः 1920 वर्षे पद्मश्री पुरस्कारं च दत्त्वा महाशयमिमं समादृतवान्। आदराञ्जलयः। पश्चिमेष्या युद्धपश्चात्तले विश्वतैलविपण्याः नियन्त्रणम् अमेरिका राष्ट्रम् अलभत। सौदी अरेबिया रष्या राष्ट्रप्रभृति विश्वस्य बृहत्तम तैलनिर्यातराष्ट्रे विरुध्य एव US प्रथमस्थानं प्राप्तः अस्ति। विश्वतैलविपण्याः नियन्त्रणम् अद्य US राष्ट्रस्य अधीने एव वर्तते। वर्षाणि यावत् तैलार्थं पश्चिमेष्या राष्ट्रान् रष्या राष्ट्रं च समाश्रितः US राष्ट्रम् अतीव तन्त्रपूर्वमेव पश्चिमेष्या युद्धपश्चात्तले ईदृशं विजयं समारूढवान् अस्ति। अतीतत्रिषु मासेषु प्रतिदिनं 1 कोटि बैरल अधिकतैलं US राष्ट्रेण निर्याणं कृतम् अस्ति। धन्यवादः।